श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ पंचदशोऽध्यायः पुरुषोत्तमयोगः। श्रीभगवानुवाच ऊर्ध्वमूलमधःशाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अधश्च मूलान्यनु सन्ततानि कर्माणि बन्धीनि मनुष्यलोके। न रूपमस्येह कथोपलभ्यते नान्तो न चान्यत् न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरुधमूलम् असङ्गशस्त्रेण दृढेन चित्वा। ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ते भूयः। तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणे। निर्माणमोहजितसङ्गदोषाः अध्यात्मनित्या विनिरुद्धकामाः मन्वै विमुक्ता सुखदुःखसन्नैः गच्छन्त्यमूढा पदमाम्यं तत्। न तद्भासयते सूर्यः न शशाङ्को न पावकः यत्तद्वा न निवर्तन्ते पद्मार परमं मम। ॐ शान्ति शान्ति शान्तिः।